manifest the powers of Mahasadashiva. Om Nityananda Paramashivoham. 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 Om Nityananda नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि. Nityanandam, we welcome all the devotees, disciples, and viewers watching this Uttamottama Seva of being offered at the feet of Sri Nityanandeshwari Parashakti Sameda Sri Nityanandeshwara Paramashiva. Also, today being the sixth day of Salakata Brahmotsavam, we are also celebrating the presence of Lord Venkateshwara. Paramashiva, who is beyond form and the formless, assume forms just for the sake of the devotion of the devotees. Very long ago, when the universe was just created, Lord Brahma and Vishnu had a quarrel amongst them. Both of them were struck in the pattern of arrogance, and they thought themselves to be greater than Paramashiva. To remove this arrogance, Paramashiva took the form of the Lingodbhava Murti as a huge shaft of light. Then he instructed Brahma and Vishnu to search for Paramashiva's head and the feet, respectively. So both of them started traveling. Brahma started traveling upwards and Vishnu started traveling downwards.
As Paramashiva's form is all pervasive, Brahma and Vishnu searched in the Swargas and the Patalas for Paramashiva's head and the feet, but both of them were unable to find it. Vishnu, dropping his pattern and his ego at Paramashiva's feet, he surrendered to Paramashiva, accepting his defeat, and Paramashiva gave him the experience of enlightenment. But whereas Lord Brahma was stuck up in the pattern of arrogance, and he lied to Paramashiva, telling that he has already reached the head of Paramashiva. Knowing that Brahma had lied to him, he took the form of Kalabhairava and cut the fifth head of Brahma, which resembled his ego and arrogance. In the same way, Paramashiva assumes form again and again just for removing our arrogance and granting us the experience of enlightenment. Just as how Sri Krishna says in the Bhagavad Gita, Yada yada hi dharmasya glanirbhavati bharata abhyutthanam dharmasya tatatmanam srijamiham. Again and again he is born to establish the dharma and the science of enlightenment. In this yuga, in the modern era, Paramashiva has assumed the form of Bhagavan Jagadguru, the supreme pontiff of Hinduism, His Divine Holiness, Bhagavan Sri Nityananda Paramashivam. As an incarnation, as the Paramashiva incarnate, Swamiji has took up the responsibility of reviving all the enlightenment ecosystems around the world, calling it Sri Kailasa. Sri Kailasas are the enlightenment ecosystems which were established long ago and are being revived by His Divine Holiness Sri Nityananda Paramashivam. Swamiji has chosen this very sacred land, the Kshetra of Adi Kailasa Nityananda Pitha. Thousands of years ago, Paramashiva had assumed physical form with the same body and the form which he assumes in Mahakailasa. He had assumed the same form and the same body in this very Kshetra and revealed the Vedagamas and the Upanishads to the Saptarishis, Parvati and Nandi. Also, in the Treta Yuga, Sri Ramachandra Prabhu had been here and worshipped the very same Swayambhu Nityanandeshwara whom we worship till date. Also, Sri Ramachandra Prabhu had received the Vedagamas and the Upanishads from Paramashiva in this very land. He took out the essence of all the Upanishads and gave it to Sri Anjaneya Swami on his request as the Muktikopanishad also in this very same land. Paramashiva manifests as the Nijavatara and Archavatara also here. As Nijavatara, he manifests as a banyan tree, the Kalpataru, and the Archavatara, he manifests as Swayambhu Nityanandeshwara. Paramashiva assumes the form of Archavatara, so we can worship him and offer our gratitude to him. The sacredness of this Kshetra itself has the intelligence and power to manifest what we want as reality. The Kshetra itself acts as a Kalpataru, that which manifests our reality and gives us boons.
today we'll be offering the Uttamottama Paksha Upachara Puja at the feet of Sri Nityanandeshwari Parashakti Sameta Sri Nityanandeshwara Paramashiva. The word Uttama in Sanskritam means the best. So what we'll be offering today is the Uttamottama Puja, which is the best of the best. What is the best of the best? What we have is our consciousness. We'll be offering many dravyams and many other rituals as prescribed in the Shaivagamas by Paramashiva. All the various upacharas and offerings which will be offered are nothing but different dimensions and manifestations of our consciousness. Now, let's drop our incompletions and patterns at the feet of Sri Nityanandeshwara Paramashiva and enter the Uttamottama Paksha Upachara Puja. Thank you, Nityanandam. I bless you all. Let you all open all your three eyes and manifest the powers of Mahasadashiva. Om Nityananda Paramashivoham. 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 Shri Gurubhyo Namaha Harihi Om. Gananam Tva Ganapatigum Havamahe Kavim Kavinamupamashravastamam Jyeshtarajam Brahmanam Brahmanaspata Anachrinvannotibhistida Sadanam. Om Shri Mahaganapataye Namaha. Prano Devi Saraswati Vajebhirvajinivati Dhinam Avitravato Saraswatyai Namaha. Shri Gurubhyo Namaha Harihi Om. Shri Kanto Matulo Yasya Janani Sarvamangala Janakashankaro Devas Sambandhe Kunjarananam Yashivo Nama Rupabhyam Ya Devi Sarvamangala Trayosmyam Smaranat Pumsam Sarvato Jayamangalam Sarvato Jayamangalam Sarvato Jayamangalam.
या देवी स्तूयते नित्यं विबुधैर्वेदपारगैः सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती दोर्भिर्युक्तां चतुर्भिः स्फटिकमणिमयीम् अक्षमालां दधानां हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना चतुर्मुखमुखाम्भोजवदनं समधूमम मानसे यमदां नित्यं सर्वशुक्ला सरस्वती शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात् श्रीकान्तद्रुहिणोपमन्युतपन स्कन्देन्द्रनद्यादयः प्राचीना गुरवोऽपि यस्य करुणा लेशाद्गदा गौरवं तं सर्वादिगुरुं मनोज्ञवपुषं मन्दस्मितालङ्कृतं चिन्मुद्राङ्कितमुद्रपाणिनलिनं चित्ते शिवं कुर्महे। शाक्तेनानेन सकलो विज्ञेयो निष्कळः शिवः क्षित्यादिकुटिलाप्रान्तमन्त्रसिंहासनस्थितं शुद्धस्फटिकसङ्काशं द्वात्रिंशल्लक्षणान्वितं पद्मासनस्थं पञ्चास्यं प्रतिवक्त्रं त्रिलोचनं दृक्क्रियेच्छाविशालाक्षं ज्ञानचन्द्रकलान्वितं धवळेशानवदनं वीततत्पुरुषाननं कृष्णाघोरमुखोपेतं रक्ताभोत्तरवक्त्रकं सुश्वेतपश्चिमास्यैकं सद्योजातं समूर्तिकं नागोपवीतिनं शान्तं जटाखण्डेन्दुमण्डितं शक्त्यसीशूलखट्वाङ्गवरव्यघ्रकराम्बुजं दक्षिणैरथवामस्थैडमरुं बीजपूरकं नागाक्षसूत्रनीलाब्जबिभ्राणपञ्चभिक्करैः दिव्यगन्धानुलिप्ताङ्गं दिव्यपुष्पैरलङ्कृतं हारकङ्कणकेयूरैः मुद्रिताभिरलङ्कृतं सञ्चिन्त्यमूर्तेरुपरि शक्तिमात्रा विजृम्भनं लिङ्गाकारोपमर्देन भावने लिङ्गतां त्यजेत्। ध्यायेद्देवीं त्रिनेत्रां शशिनिभवदनां वेदहस्तां दधानां सव्ये पद्मं वरदमपरे चाभयं चाक्षमालां दिव्यैराभरणैर्विभूषिततनुं ब्रह्मादिभिः पूजितां देवीमेव मनोन्मणिं प्रतिदिनं कामार्थदायीं शुभाम्। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यात इषुः शिवतमा शिवं बभूवते धनुः शिवा शरव्या यातवतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषुं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवां गिरित्रतां कुरु माहि पुंसीः पुरुषं जगते शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असते
अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषके अहीकश्च सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यः असौ यस्ताम्रो अरुण उत भप्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षु श्रिता सहस्रशो वैशागुंहेड ईमहे असौ व्योपसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुतहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडजातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्नियोर्ज्यां याश्च ते हस्त इषवः पराता भगवो वप अवतत्य धनुस्त्वगुं सहस्राक्षशते शुधे निशीर्य शल्यानामुखा शिवो नः सुमना भव विद्यं धनुःकपर्दिनो विशल्यो बाणवागुम् उत अनेषन्नस्येष व आभुरस्य निषङ्गतिः या ते हेतिर्मीढुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधाय नातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय नित्यानन्दाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो ॐ धुरसि धुर्वधुर्वन्तं धुर्वतयो अस्मान् धुर्वतितं धूर्वयं वयं धुर्वामः श्री नित्यानंद श्री पराशक्ति समेत श्री नित्यानंदेश्वर परम शिवाय नमः धूपमाघ्रापयामि अथ दीपः ॐ उद्दीप्य स्वजात वेदो पक्त्यन्नरतं मम पशोगस्तमख्यमावह जीवनं च दिशो दश श्री नित्यानंद श्री पराशक्ति समेत श्री नित्यानंदेश्वर परम शिवाय नमः दीपं दर्शयामि अथ नैवेद्यम् ॐ अमृते अमृतोद्भवे अमृतवर्षिणी अमृतं श्रावय श्रावय स्वाहा श्री नित्यानंदे श्री पराशक्ति समेत श्री नित्यानंदेश्वर परम शिवाय नमः अभिषेकानन्तरं नैवेद्यं निवेदयामि मध्ये मध्ये अमृतं पानीयं समर्पयामि अमृतार्पितं नैवेद्यान्तरमाचमनं समर्पयामि ॐ तन्महेशाय विद्महे वाग्विशुद्धाय धीमहि तन्न शिव प्रचोदयात् गौरीमिमाय शिलिलानि तक्षत्येकपदी द्विपदी साचतिष्पदी अष्टापदी नवपदी बभूषि सहस्रा अक्षरा परमे व्योमन् श्री नित्यानंदे श्री पराशक्ति समेत श्री नित्यानंदेश्वर परम शिवाय नमः अभिषेकानन्तरम् आनन्दमङ्गलनीराजनं सन्दर्शयामि रक्षान् धारयामि ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः भृगुर्वै वारुणिः वरुणं पितरमुपससार अधीः भगवो ब्रह्मेति तस्मा एतत् प्रोवाच अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति
तगुंहोवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयत्यभिसंविशन्तीति तद्विजिज्ञासस्व तद्ब्रह्मेति सतपोतप्यत सतपस्तप्त्वा अन्नं ब्रह्मेति व्यजानात् अन्नाद्येव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यत सतपस्तप्त्वा प्राणो ब्रह्मेति व्यजानात् प्राणाद्येव खल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणं प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यत सतपस्तप्त्वा मनो ब्रह्मेति व्यजानात् मनसो ह्येव खल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति मनः प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यत सतपस्तप्त्वा विज्ञानं ब्रह्मेति व्यजानात् विज्ञानाद्येव खल्विमानि भूतानि जायन्ते विज्ञानेन जातानि जीवन्ति विज्ञानं प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यत सतपस्तप्त्वा आनन्दो ब्रह्मेति व्यजानात् आनन्दाद्येव खल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं प्रयन्त्यभिसंविशन्तीति सैषा भार्गवी वारुणी विद्या परमेव्यो मन्प्रतिष्ठिता य एवं वेद प्रतितिष्ठति अन्नवान्ननादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि
सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्ताते अवपुरस्ताते अवोत्तराताते अवदक्षिणात्ताते अवचोर्ध्वाताते अवाधराताते सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सु वरो गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या गणकर्षिः नृचित् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेत्पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय वरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्म